एवं गुणवत् अभ्येतद् भाष्यमेतदभिमतां शास्त्रार्थमर्यादानाम् अनङ्गीकुर्वताम् अनादरणीयमिति सर्वोपादेयत्वाभावं दोषमाशङ्क्य नायं दोषः किन्तु गुण एवेति अभिप्रेत्याह सर्वेति सर्वेषां वेदान्तानां यत्सारं निरतिशय आस्वादनीय रस रूपे परब्रह्मणि तात्पर्यम् नारायण तत्सौरभमिव दिवाकरमाभागवतां स्वास्थ्यं समीचीनं वर्तते। अद्य पाठे उपस्थेयं पाठः चलति भवतः तत्र नेट् स्यात् चेत् भवतः पाठे आगम्यते। नारायण सर्वेषां वेदान्तानां यत् सारस्यं निरतिशय आस्वादनीयरसरूपे परब्रह्मणि तात्पर्यं तत् सौरभमिव। तत्र सारः सौरभः किं घ्राणेन्द्रियसम्बन्धः भवति। यत् सुवर्णे सुगन्धि इति यद् भवति लोके प्रसिद्धं तद्वत् सौरभ आस्वादनम् अपि सौरभम् अपि सुगन्धिश्च तत् सौरभं यद् एकदेशस्थितस्यापि दिव्यपुष्पस्य सौरभम् अनेकदेश विसृमरं भवति एवं परब्रह्मणि निविष्टमपि वेदान्तवृन्द तात्पर्यं तत्तद् विद्योपक्रमागतोपाख्यानादि प्रदर्शितार्थद्वारा गुरुशिष्यक्रमादि अनेकार्थ पर्यवसायी इति तत्साम्यम्। तो अत्र यथा दिव्यपुरुषादीनाम् एकस्मिन् स्थलेऽपि स्थिताः कश्चित् पुष्पविशेषः सम्पूर्णं तस्य परितः तस्य परिमलं सर्वत्र प्रसरति विसृमरं तद्वत् परब्रह्मणि निष्ठितमपि वेदान्तवृन्द तात्पर्यं। वेदान्तवृन्द सर्ववेदान्तसारः यद्यपि ब्रह्मणि निर्विशेषे ब्रह्मणि निष्ठितम् अपि तत्तद् विद्या उपक्रमगत उपाख्यानादि प्रदर्शितार्थद्वारा विद्या उपक्रमगत विद्या यया तदक्षरमधिगम्यते ब्रह्म प्रतिपत्तिकर परब्रह्मणः तद् विद्यायाः उपक्रमे अन्तर्भूतम् उपगतः उपाख्यानादि प्रदर्शितार्थद्वारा गुरुशिष्यक्रमादि अनेकार्थ पर्यवसायी इति साम्यम्। तो तत् सुरभिः ब्रह्मणि एक तत्र दृष्टान्ते सुरभिः दिव्यपुष्पं परब्रह्म स्थानीयम् और सर्वत्र अनेक देश विसृमरं तत्र भवति गुरुशिष्य परंपरातः सूत्र विद्या उपक्रमगत उपाख्यानादि द्वारा गुरुशिष्य क्रमादि अनेकार्थ पर्यवसायी यत् क्रमः भवति तत्र तस्य सौरभं सुरभिः तावत् प्रसरति। यद्यपि सारस्येव सौरभम् इति मयूरभ्यंसकादि समासतोऽपि संभवति तथापि आस्वादः सारस्य शब्देन रसरूपतया अध्यवसिते तात्पर्य एव प्रथमान्वय दशायां मुख्यतया अन्वेति इति पुनः पठ्यताम्। अत्र यद्यपि सारस्यम् एव सौरभं सर्ववेदान्त सारस्य यत् प्रोक्तं तत्र सारस्य सौरभ अत्र सारस्यम् एकं पदं भवति अत्र षष्ठी नास्ति। सो सर्ववेदान्त सारस्य सौरभास्वादम् इति सारस्यम् एव सौरभं तत्र सारस्यम् एव सौरभम् इति मयूरव्यंसकादिवत् मयूरव्यंसकादि समासोऽपि संभवति। तथापि सारस्य शब्देन रसरूपतया अध्यवसिते तात्पर्य एव प्रथमान्वय दशायां मुख्यतया अन्वेति। पूर्वपदार्थ
प्राधान्य सिद्ध्यर्थम उपमिति समासोऽत्र ग्राह्यः। ग्राह्यः उपमिति समासः सौरभ्य सारस्य सौरभ इति सारस्य सौरभ सारस्य सौरभम् अत्र उपमिति समासः प्राधान्य सिद्ध्यर्थम उपमिति समासः अत्र ग्राह्यम् एवं च तात्पर्य सौरभम् इव उपमया तात्पर्यं सौरभम् इव उपमया तात्पर्यतो वेदान्तवृन्दस्य दिव्य सौरभवत् पारिजात स्तपकोपमा व्यज्यत इति एकदेश विवर्ति रूपकवद् एकदेश विवर्तिनी उपमेयम्। उपमान उपमेयम् इति एकदेश विवर्ति रूपकालङ्कारः रूपकवत् एकदेश विवर्तिनी उपमेयम्। प्रसिद्धं हि पारिजातस्तवकस्य संकल्पित सकलार्थप्रदायित्वं हरिवंशे पारिजात संहितायाम्। तत्र पारिजातः पारिजातस्तवकः पारिजातस्तवकम् अभीप्सितं प्रापयति संकल्पित सकलार्थप्रदायित्वं तत्र हरिवंशे पारिजात संहितायां। तथा वेदांत वृंदमपि सेविनां मोक्षप्रापणेन न यदि पितृलोक कामो भवति संकल्पादेवस्य अस्य पितरः समुत्तिष्ठन्ति इत्यादि दहर विद्यायाम् अक्षरां वर्धते। अत्र दहर विद्यायां स यदि पितृलोक कामो भवति दहर विद्याया उपासकः तस्य संकल्पादेवस्य पितरः समुत्तिष्ठन्ति इत्यादि श्रुत्युक्त रीत्या संकल्पित सकलार्थप्रदायित्वं तस्थाम्यम्। अर्थान्तरूहेऽपि सकलं नाम ब्रह्म एव सकलं भवति। मोक्षः सर्वेषाम् एव प्राप्तव्यानां किं भवति मोक्षे पर्यवसानम् अत्यन्त दुःखस्य आत्यन्तिकी निवृत्तिः परमानन्दस्य प्राप्तिः येन प्राप्तं तेन सकलं प्राप्तं। सकलवत् सकल प्रापक पुष्पवत् पारिजात पुष्पवत् सेविनां संयति श्रुत्युक्तरीता संकल्पित सकलार्थ प्रदायी इति सत्साम। एवं पारिजात स्तबक सौरभ व्यापिनो वेदांत तात्पर्यास्वाद आसमन्तात् साकल्येन अनुभवः तेन मोदयितुं शीलम् येषाम् इति ताच्छील्यार्थे णिनि प्रत्ययः। ताच्छील्ये सौरभास्वाद मोदिना मुद धातु तत्र मोदिना मुदहर्षे यस्मिन् ये प्रत्ययः कः वर्तते णिनि प्रत्ययः ताच्छील्ये अर्थे णिनि ताच्छील्ये अर्थे तत्साधु किं तत्साधु तत्शील्य तत्साधुकारिषु मोदितुं शीलं स्वभाव सिद्ध वेदांतार्थ तात्पर्य श्रद्धावतामित्यर्थः। केषां भवति तादृशः साकल्येन अनुभवः स्वभाव सिद्ध वेदांतार्थ तात्पर्य श्रद्धावताम् इत्यर्थः। वेदांत तात्पर्ये यत् वेदांत तात्पर्य यस्मिन् अर्धे वेदांतानां पर्यवसानम् अर्थात् प्रथमे स्मर्यताम् ओम नमो अहम् अर्थाय। अहं नास्मि इति अस्मिन् कस्यापि ईदृशः प्रत्ययः न भवति अपि मन्दस्य, किन्तु अहम् अस्मि एव इत्येव सर्वेषां प्रत्ययः। एकः अत्र श्लोकः उतैनं गोपादशनदशन्नुदाहार्यः सदृष्टो मणयातिनः। अहमहं प्रत्ययाकारेण यः सर्वेषां प्राणिजातानां हृदये स्फुरति। आबालगोपवृद्धानाम् उदाहारीणां येषां हृदये अहम् अस्मि इति सर्वेषां प्रत्ययः अहम् अस्मि इति प्रत्ययपूर्वकम् एव अन्य व्यापाराः मानसिकम् और बाह्यं वा भवति। स्वभाव सिद्ध वेदांत तात्पर्य श्रद्धावताम्
अस्मिन् एव अहमर्थे वेदान्तानां स्वभावसिद्धे अस्मिन् अर्थे वेदान्तानां किं भवति तात्पर्यम् अस्ति इति येषां दृढं निश्चयः निश्चयदार्ढ्यम् अभूत् तत्र श्रद्धा येषाम् उत्पन्ना शेषवेदान्तानां स्वभावे अहमर्थे पर्यवसानं तात्पर्यं भवति इति अस्मिन् विषये श्रद्धापिताः ते भवन्ति अवश्यं मोदन्त इत्यर्थो वा आवश्यकः अधमर्ण्ययोर्णिनिः अत्र आवश्यक अधमर्ण्ययोर्णिनि प्रत्ययः भवति इति सूत्रेण प्रत्ययः ये ताच्छील्येपि भवति और अधमर्ण्ययोः आवश्यकाधमर्ण्ययोः इत्यत्रापि णिनि प्रत्ययः भवति। अनेन सूत्रेण भक्ति पारवश्यात् तदा करणनमात्रेण आवश्यकम् अस्मिन् आकस्मिकम् आनन्दं प्राप्नुवताम् इत्यर्थः। सौरभस्वादमोदिनः के खलु सर्ववेदान्तसार सौरभ आस्वादमोदिनः के खलु ये भक्तिपारवश्यात् तदा करणनमात्रेण तदा करणनम् अहमर्थाकरणमात्रेण आवश्यकम् आकस्मिकम् आनन्दं प्राप्नुवताम्। आकस्मिकम् आनन्दं प्राप्नुवताम्। आकस्मिकम् आनन्द सहजम् आनन्द यदि आनन्दस्य अकृत्रिमत्वात् सहजत्वात् और आनन्दस्य स्वस्वरूपत्वात् तत्र आनन्दे ये तर्ह्येव आनन्दवल्यां प्रोक्तं श्रोत्रियस्य च कामः तस्य अकामः ये मनुष्याणाम् स एको मानुष आनन्दः श्रोत्रियस्य अकामः तस्य च आनन्दः सहजः अकृत्रिमम् तत्र क्रमेण न भवति। तत्र मानुष्यानन्दम् आरभ्य प्रजापति पर्यन्तानां क्रमः भवति भूरादिलोकसम्बन्धी तत् इह नास्ति, किन्तु स्वात्मानन्दस्य साहसिकत्वम् अपि भवति। आकरणनमात्रेण आवश्यकम् आकस्मिकम् आनन्दं प्राप्नुवताम्। श्रवणमात्रेण श्रवणे सकृतश्रवणेनैव येषाम् आवश्यकम् अर्थात् श्रवणेन तु नूनम् एव तत् स्वात्मानन्दस्य सम्प्लवः भवति आकस्मिकम् और आकर्णनमपि अत्र श्रीचरणः भक्तिपारवश्यात् भक्त्यातिशय तत्र एकः तत् उपायः वर्तते विज्ञानभैरवे अत्यन्तविरक्तस्य नितरां यस्य भक्त्याविष्टः यदानीं भवति तदानीं तस्य भैरवसमावेशः जायते। स आत्मनः पूर्णं नित्यशुद्ध मुक्तस्वभावं प्रत्यभिजानाति। तस्य यादृशी अवस्था भवति ताम् अवस्थाम् अनुचिन्तयन्नपि स्वयं तादात्म्यापत्तिर्भवति। अवश्यम् आकस्मिकम् आनन्दं प्राप्नुवतां ते भवन्ति सौरभास्वादमोदिनाम्। एवं भूतानां शिवनिष्ठानां सर्वात्मना शिवं प्रपद्य तमेव सर्वदा ध्यायतां आर्याणां पूज्यानां सद्गुणानाम् एतद् भाष्यं महानिधिः। एवं भूतानां शिवनिष्ठानां शिवनिष्ठाः तदनन्तरं के भवन्ति ये मूर्ति विग्रह वह्निः सूर्य इत्यादौ शिवबुद्धिमात्रं क्रियते न प्रतीकेन हि सह ब्रह्मदृष्टिरुत्कर्षात्। अत्र शैवागमपक्षे शिवदृष्टिरुत्कर्षात् शिवनिष्ठानां सर्वात्मना शिवं प्रपद्य सर्वत्र शिव एव सर्वं प्राणी सर्वेषां रूपं बिभर्ति अर्थात सर्वं शिवमयं जगत्। एवं येषां प्रत्ययः जातः और सर्वदा ध्यायतां तमेव सर्वात्मानं परमेश्वरं
शिवं ये अनिशं ध्यायन्ति ते आर्याः, ते भवन्ति आर्याः, त एव पूज्याः, त एव सत्पुरुषाः, तेषां वयं भाष्यं महानिधिः। वन्द्या ये शिवगर्भे स्थापिताः, शिव शिव परंपरया शिवोपदेशं प्राप्तवन्तः, ये शिवा शिवे शिवेन तादात्म्यापन्न, सर्वात्मरूपेण शिवेन तादात्म्यापन्न, सर्वात्मानं शिवं स्वात्मा भेदेन ये हि अभ्युपगतं तेषां इत्तत् भाष्यं महानिधिः। निधिः शिवधि यथा निर्णयेन भाष्यं महानिधिः यथा महानिधिः अतिदरिद्रैः अस्माकं तस्मात् लब्धो दर्शनमात्रेण महानन्दकरः। ये कश्चित् चिरदरिद्रः यकस्मात् महानिधिं प्राप्नुयात् स किं करोति? हसति कूर्दति फूर्दति अत्यधिकः प्रविष्टः भवति। तद्वत् अकस्मात् लब्धो दर्शनमात्रेण महानन्दकरः तदभिमत सकलार्थप्रदश्च तथेदम् अपि भाष्यं मुक्तरूपैः सत्पुरुषैः दृष्टं दर्शनमात्रेण सत्यपरनिर्वृत्तिकरं सकल वेदान्तार्थ निर्णयेन निरंतर शिवध्यानोपयुक्त तदीय निखिल मांगल्य भवतां पुस्तके मांगल्यं वर्तते, मंगल्यं वर्तते, किन्तु निखिल मांगल्यमेव निखिल मांगल्य गुण विग्रहादि यथार्थ्य बोध समर्पकं च इति तत् साम्यं अतिदरिद्रेण यदि अकस्मात् दर्शनमात्रेण यदानीं महासिद्धिः प्राप्यते तत् आनन्दस्य संप्लवः यद् भवति तत् एकस्तु आवश्यकं भवति। कश्चित् उन्मत्तः बालः स शिवधिं प्राप्य अपि तस्य आनन्दः न भवति। नहि तत्र अवश्यमेव यद् भवति आकस्मिकं च भवति, तत्क्षणात् भवति। तादृशम् आनन्दं भवति शिवनिष्ठानाम् आर्याणां। महानिधिः भाष्यरूप महानिधिः तादृशी वर्तते। यावत् स्वात्मा सद्भावेन एकस्मिन् तन्त्रे विलिखितं यः 37 तत्त्वानि जानाति तस्य सर्वाः सम्पदाः समुल्लसन्ति। यतोहि सर्वे समुदय एकैकं कृत्वा एकैकस्मिन् तत्त्वे सम्पत्तिर्न भवति। वस्तुतः ये 37 तत्त्वात्मकं प्रपञ्चं जानाति तेन सम्पूर्णं प्राप्यते। सर्वापि सम्पदा सर्वापि निधयः तेन प्राप्यन्ते। तद्वद् एनं भाष्यं महानिधिं प्राप्य आर्याः शिवनिष्ठाः अतीव प्रदृष्टाः भवन्ति। एवं च यानुद्दिश्य इदं भाष्यं विरच्यते तदादरणीयत्वस्य अवैकल्ये किमन्यद् अन्येषाम् अनादरेण मदुक्तिश्चेदन्तरमदयति सुधी भूयः सुधियः स्यादल सपुरुषानादरैः इति न्यायाः। यानुद्दिश्य इदं भाष्यं विरच्यते तद् आदरणीयत्वस्य अवैकल्ये किमन्येषाम् अनादरणेन। ये आर्याः सन्ति, शिवनिष्ठाः सन्ति और ये वेदांत सारस्य सौरभस्य आस्वाद मोदिनाः सन्ति, तेषां महता आर्भट्या सम्भ्रमपूर्वकम् उल्लिखितं तेषां भाष्यं महानिधि। अन्ये तु विराकाः अनादृता किमन्येषाम् अनादरेण। तो अत्र अनेन न्यायः दीयते मदुक्तिश्चेदन्तर् मदयति सुधी भूय सुधियः किमस्याः नाम स्यात् अलसपुरुषानादरवरैः। किमस्याः अस्य मदुक्तिः यदि मोदयति सुधियः सुधी भूयः सुधियः मदुक्तिभिः यदि मोदमानाः सन्ति
किमस्या नाम स्यात् अलसपुरुषादनादरभरि अस्मिन् ये अलसाः सन्ति ये एतान् आसाद्य अधिगन्तुमपि न शक्नुवन्ति वेदान्तशास्त्रश्रवणालसानाम् इत्यादिवत् तो तेषां न कस्यापि नात्र कस्यापि दोषः यदि न्यायात् प्रत्युत दधीच्यादि शापदगदेभ्यस्तेभ्यः तेभ्यश्चोरेभ्यो महानिधिवत्यत्वात् गोपनीयमेव तद इति अनादरणम् अनुगुणमेव इति भावः। दधीचिना केचन चौराः शप्ता तेन शापेन ते चौराः वराका दग्धा। तो चौरेभ्यः शापदग्धेभ्यस्तेभ्यः तेभ्यश्चौरेभ्यो महानिधिवद् यत्नात् गोपनीय। दधीच्यादिभिः शापेन केचन जना चौरा अभूवन् इति मन्ये अत्र कश्चित् आख्यानकं वर्तते। तो तेभ्यः चौरेभ्यः यथा महानिधिः शेवधिः रक्षते गोपनीया स्थाप्यते तद्वत् भाष्य महानिधिः तदा अनादरणम् अनुगुणम् एव इति भावः। अनधिकृतेभ्यः गोपनीयं सेवधिष्ठेयं किं वर्तते विद्याः वै ब्राह्मणमाजगाम सेवधिष्ठेयं नमा सेवतिष्ठेयं नमां कस्मै दद्यात् यास्क उक्तिः सेवतिष्ठेयं यथा स्याम् नानर्जवे नासूयकाय नमा शठाय ब्रूयात् नानर्जवे नासूयकाय। तद्वत् अत्र असूयका शठ इत्यादीनाम् अनादरणम् अनधिकारिणाम् अनादरः अनुगुणम् इति भावः अन्येषां व्यावर्तनाय। इदानीं जिज्ञासाधिकरणम्। भवता कदाचित् ब्रह्मसूत्रस्य ब्रह्मसूत्राणां स्वाध्यायः कृतं? न कृतं किन्तु न तो। अच्छा, ये प्रथम चत्वारि सूत्राणि स्मर्यन्ते किम्? प्रथमे किमस्ति? प्रथमसूत्रे प्रथमे सूत्रे अथातो ब्रह्मजिज्ञासा। द्वितीयं जन्माद्यस्य इति यथा शास्त्रयोनित्वात्। तत्तु समन्वयात् वर्तते तत्र तत्तु समन्वयः। अस्माभिः पाठ्यक्रमे चतुर्सूत्रे वर्तते। चतुस्सूत्री एव वर्तते किन्तु बहु क्लिष्टं वर्तते। मया किञ्चित् इति कृतं सप्तप्राणपर्यन्तं प्राणेषु किञ्चित् क्या वर्तते इति। अथ जिज्ञासाधिकरणं ननु इदं शास्त्रं नारम्भणीयम्। ननु ये वादी आशंकते तत्र अस्य किं भवति ग्रन्थारम्भ हेतुः ग्रन्थारम्भ हेतुः अथ शब्दस्य मंगलपूर्वकं नहीं ग्रन्थारम्भ हेतुः भवति अनुबन्धाः अनुबन्धा भवन्ति अनुबन्धचतुष्टयम्। वादिना पूर्वं वादिमतम् आरभ्यते ननु इदं शास्त्रं नारम्भणीयम्। अत्र चिकीर्षितस्य वेदान्तविचारस्य सकलवेदविचारार्थं प्रवृत्तेन धर्ममीमांसाशास्त्रेण सिद्धत्वात्
यत् वेदांत विचारे यत् सकल वेद विचारः यद् भवति तत् धर्ममीमांसा पूर्वमीमांसायां पूर्वमेव अन्तर्भूतं किमनेन ब्रह्मणेन ये कर्मेषु एकदेशिना भवन्ति वेदानां आम्नायस्य क्रियार्थत्वात् अनर्थक्यम् अनर्थानाम् अतदर्थानाम् एनं पुरस्कृत्य कथ्यते यत् अत्र चिकीर्षितस्य वेदान्तविचारस्य सकलवेदविचारार्थं प्रवृत्तेन धर्ममीमांसाशास्त्रेणैव सिद्धत्वात् ग्रन्थारम्भः शास्त्रारम्भः किमर्थं स्यात् न च तत्र धर्मपरस्यैव वेदभागस्य विचारो वृत्तो न कृतस्नस्य धातो धर्मजिज्ञासा इति तदुपक्रमात् इति वाच्यम्। तो तस्य प्रत्युत्तरं भवति कि तत्र धर्मपरस्य एव वेदभागस्य विचारः वृत्तः। पूर्वमीमांसायां कर्ममीमांसायां केवलं धर्मपरस्य एव वेदभागस्य अर्थात् केवलं कर्मभागस्य एव कर्मकाण्डपरस्य एव वेदभागस्य तत्र विचारः वृत्तः। तत्र उपासना इत्यादिकं तु न भवति पूर्वमीमांसायां। पूर्वमीमांसायां प्रायशः ब्राह्मणग्रन्थाः एव भवन्ति, आरण्यका नहीं। मंत्र और ब्राह्मण मंत्र ब्राह्मणयोः केवलं धर्मपरत्वात् एव विचारः वृत्तः संपूर्णस्य त्रिकाण्डाशेषस्य अर्थात् कर्मोपास्ति और ज्ञान संपूर्णस्य तत्र विचारः न कृतम्। अथातो धर्मजिज्ञासेति तदुक्रमात् इति वाच्यम्। तत्रत्य अथशब्दार्थपर्यालोचनतया तत्र कृष्णस्य वेदस्य विचारश्चिकीर्षित इत्यवधारणात् अथातो धर्मजिज्ञासा इति तत्र उपक्रमः वर्तते प्रथमं सूत्रं। तत्रत्य अथातः इति शब्दस्य अर्थपर्यालोचनतया तत्र कृष्णस्य वेदस्य विचारश्चिकीर्षित इत्यवधारणात् तत्र हि अथशब्देन कृष्णस्वाध्यायाध्ययनानन्तर्यं कर्तव्यस्य विचारस्य उच्यते। अतःशब्देन कृष्णस्वाध्यायस्य विवक्षितार्थत्वं तत्र हेतुत्वेन उच्यते। यदि तत्र कृष्णस्य वेदस्य विचारस्तदैव कृष्णस्य स्वाध्यायस्य अध्ययनं पूर्ववृत्तम् अवीक्षत इति तदानन्त आनन्तर्यवचनम् उपपद्यते। अच्छा, अथशब्दस्य कृष्णस्य वेदस्य विचारश्चिकीर्षिता ये पूर्वपक्षे। तत्र अथशब्देन कृष्णस्वाध्यायाध्ययनानन्तर्यं संपूर्ण स्वाध्यायस्य स्वाध्यायाध्ययनम् अत्र संपूर्णस्य वेदस्य एव तावत् अनेन ग्रहणं भवति। कर्तव्यस्य विचारस्य उच्यते। वेदान् अधीत्य तदनन्तरं यद् विचारः क्रियते तदनन्तर्यं कर्तव्यस्य विचारः। वेदाध्ययनानन्तर्यं कर्तव्यं यद् भवति, कर्तव्यं नाम दारपरिग्रह अग्न्याधानपूर्वकं दर्श पौर्णमास ज्योतिष्टोमादि कर्तव्यानां विचारः तत्र भवति अथशब्देन अथातो धर्मजिज्ञासा शब्देन कृष्णस्य स्वाध्यायस्य विवक्षितार्थत्वं तत्र हेतुत्वेन उच्यते। अतः इत्येन कृष्णस्य स्वाध्यायस्य तत्र कृष्णं केवलं स्ववेदशाखामात्रं नास्ति, सम्पूर्णस्य वेदराशे वेदचतुष्टय्याः अस्मिन् प्रतिवेद उपनयनरीत्या 48 वर्षाणि लगन्ति। तो कृष्णस्य स्वाध्यायस्य अध्ययनं पूर्ववृत्तम् अवीक्षत इति तदानन्तर्यवचनम् उपपद्यते। अनन्तर्यवचनं तदनन्तरम् उपपद्यते। कस्मिन्? कर्ममीमांसा धर्ममीमांसायाम्। अथातो
धर्म जिज्ञासा इति अत्र अथ शब्दः व्याख्यातम्, अतः शब्दं व्याख्यातम् और अस्य आनन्तर्यम् अर्थात् स्वाध्यायानन्तर्यम् इति व्याख्यातम्। विवक्षितार्थतायाः तस्मिन् साध्ये हेतुत्वं तस्मिन् साध्ये हेतुत्वं च तदैव उपपद्यते। विवक्षितार्थता अत्र विवक्षितार्थता कस्य आनन्तर्य स्वाध्यायस्य आनन्तर्यं कस्य स्वाध्यायानन्तर्य स्वाध्यायानन्तरं तत्र विवक्षितार्थतायाः तस्मिन् साध्ये हेतुत्वं तदैव उपपद्यते। अतो यथा चतुर्गृहीतान् याज्यानि भवन्ति न हि यत्र अनुयाजा युज्यन्ते इत्यादि इति आतिथ्या प्रकरणे प्रकरणगतेन वाक्येन आतिथ्यायाम् औपभृताष्टगृहीत व्यवच्छेदे क्रियमाणे अपि अनुयाजाभाव रूप हेतु साधारण्यात् अन्यत्रापि यत्र इष्ट्यन्तरे अनुयाजानाम् अभावः प्रमितः तत्र सर्वत्रापि स सिद्ध्यति। आतिथ्ये अनुयाजाभावः यस्मिन् यत्र क्वापि अनुयाजाभावः प्रमितः तत् सर्वत्र तस्य अनुयाजस्य अभावः सिद्ध्यते। तत्र इष्ट्यन्तरे इष्टीनाम् अन्तरे चतुर्गृहीतान् याज्यानि भवन्ति न हि यत्र अनुयाजा युज्यन्ते। ये गृहीतानि याज्यानि भवन्ति। चतुर्विधानि अत्र चतुर्विधानि होमसमये द्विदलं वर्तते न तत्र आज्यं गृहीत्वा चतुर् एकं द्वे त्रीणि चत्वारि इति चतुरात्र आज्यं गृहीत्वा होमं कुर्यात् इति वर्तते। तत्र आतिथ्या प्रकरणे तत्र वाक्येन आतिथ्यायाम् एव औपभृत अष्टगृहीत व्यवच्छेदे क्रियमाणे अनुयाजाभावरूप न यत्र अनुयाजा युज्यन्ते तत्र अनुयाजाः इत्यस्य अभावः वर्तते। अनेन प्रमितः अनेन एवं प्रमा भवति यत् सर्वत्रापि अनुयाजा भाव यत्र इष्ट्यन्तरे अनुयाजानाम् अभावः प्रमितः सर्वत्रापि ससिद्ध्यति। यथा वा क्षितिमात्रं निर्दिश्य सर्वकर्तृकत्वे साध्यमानेपि कार्यत्वहेतु साधारण्यात् अन्यत्रापि यत्राङ्कुरादौ कार्यत्वम् अनुसंहितम् अस्ति तत्र सर्वत्रापि तत् सिद्ध्यति। क्षितिमात्रं भूमिं निर्दिश्य सर्वकर्तृत्वे साध्यमान कार्यत्वहेतु साधारणानि अत्रापि अंकुरादौ कार्यत्वम् अनुसंहितम् अस्ति। क्षितिमात्रं निर्दिश्य भूमौ अंकुराः तत्र अंकुरं निर्दिश्य भूमिं निर्दिश्य अंकुरादौ कार्यत्वम् अनुसंहितम् अस्ति इति तत् सर्वत्रापि तत् सिद्ध्यति। एकस्मिन् देशे यत्र अंकुरादि प्रस्फुटनं निरीक्ष्य क्षेत्रे पृथिव्यां तत्र सर्वत्र पृथिव्याम् अंकुराः समुत्पन्नाः इति निर्दिश्यते इति अनुमीयते। अग्रे पठ्यताम्। तथात्र धर्मजिज्ञासेति विशिष्य प्रतिज्ञानेपि हेतुसाधारण्यात् धर्मपरात् अन्यत्रापि वेदभागे विचारः कर्तव्यः सिद्ध्यति। किंच धर्मशब्दः ब्रह्मसाधारण्येन अलौकिक श्रेय साधनमात्रवाचीति प्रतिज्ञापि साधारण्येव तस्य कार्यमात्रयाचित्वेपि कृतसाङ्गवेदाध्ययनस्य वेदार्थम् एव
जिज्ञास औचित्यात् अत्रत्यं धर्मपदं वेदार्थमात्रोपलक्षणं पर्यवस्यति। तस्य वेदार्थमात्रपरत्वेऽपि स्याच्चैकत्य ब्रह्मशब्दवत् इति न्यायेन चोदनालक्षणोऽर्थो धर्म इति द्वितीयसूत्रगत धर्मशब्दस्य अलौकिक श्रेयस्साधनकार्यपरत्वोपपत्तेः चोदनाशब्दस्य लिङ्गादियुक्त तद्रहितवाक्यसाधारण्येन प्राप्ति बाधरहितार्थ वेदमात्रपरत्वे द्वितीयसूत्रगतस्यापि धर्मशब्दस्य अलौकिक श्रेयस्साधनमात्रपरत्वस्य वेदार्थमात्रपरत्वस्य परत्यस्य वा उपपत्तेश्च स्पष्टं भवति। चोदनार्थो धर्म जिज्ञासा वेदार्थ सांग वेदा कृतसांग वेदाध्ययनस्य वेदार्थ एव जिज्ञासा औचित्यात् अत्यं धर्मपदं वेदार्थमात्रोपलक्षणं पर्यवस्यति। ब्राह्मणेन निष्कारणो षडंगो वेदो अध्ययो ज्ञेयश्च इत्यत्र के वेदना वेदार्थमात्रोपलक्षणं धर्मपदम् अथातो धर्मजिज्ञासा इत्यस्मिन् धर्मशब्दः धर्मपदं वेदार्थमात्रोपलक्षणं पर्यवस्यति। तत्र वेदार्थमात्रपरत्वेऽपि स्याच्च एकस्य ब्रह्मशब्दवत् इति न्यायेन चोदनालक्षणोऽर्थो धर्म इति द्वितीयसूत्रगत धर्मशब्दस्य लौकिक श्रेयस्साधनकार्यपरत्वोपपत्तेः चोदनाशब्दस्य लिङ्गादियुक्त तदरहितवाक्यसाधारण्येन प्राप्तिबाधः रहितार्थक वेदमात्रपरत्वे तस्मात् निर्विषयमिदं शास्त्रं नारम्भणीयम् इति आशंकां निराकुर्वन् एव प्रथमसूत्रव्यावर्तनीय प्रयोजनाद्यभाव प्रयुक्त शास्त्र अनारंभ शंकोत्थापनाय भूमिकाम् आरचयति। अनु कस्य भवति अनुयाजा युज्यन्ते इत्यादिवत् यत्र अनुक्तं यत् भवति अन्यत्रापि अर्थात् धर्मजिज्ञासा इति अत्र पदे वेदार्थमात्रस्य वेदमात्रपरत्वम् एव तावत् अभिप्रेतम् अस्ति। मीमांसकानां मते ब्रह्मजिज्ञासा इत्यादिकं न भवति नास्ति आवश्यकम्। तत्र सूत्रसन्दर्भरूपे शास्त्रे औपनिषदि उपसमीपे परब्रह्मणो निषीदन्ति वर्तन्त इत्युपनिषदो वेदान्ताः। इहोपनिषदि मीमांसा समारभ्यते अर्थः। औपनिषदि इह ते हि साक्षात् परे ब्रह्मणि तात्पर्येण वर्तन्ते न तु कर्मभागवत् तदाराधन रूप यज्ञादि विधान द्वारा तत्संबन्धिनि। उपनिषद भागः उत्तरमीमांसा ब्रह्मकाण्डः कस्मिन् अर्थे वर्तते ब्रह्मणि साक्षात् परे ब्रह्मणि तात्पर्ये वर्तन्ते तु कर्मभागवत् तदाराधन रूप यज्ञादि विधान रूप द्वारा तत्संबंधिनी तद्विषया मीमांसा तदर्था विधानोपयोगी न्याय प्रधानात्मिका समारभ्यते भगवतावादरायणेन प्रस्तूयते। तद्विषया मीमांसा परब्रह्म विषया मीमांसा तदर्था विधानोपयोगी न्याय ग्रथनात्मिका। ब्रह्ममीमांसायाः अर्थाभिधान उपयोगी न्यायग्रथनं सूत्रादिरीत्या अयम् एव अर्थः ग्रथनात्मिका समारभ्यते भगवतावादरायेण प्रस्तूयते। समारम्भः प्रस्तुतिः उपनिषदीति सप्तम्यन्तपाठे पाठेषु पाठेऽपि एवमेव अर्थः। तस्य इहोपनिषदी मीमांसा आरभ्यते। औपनिषदी इति पाठे उपनिषदी इह औपनिषदी उपनिषदीति सप्तम्यन्तपाठे अपि उपनिषदी औपनिषदी मीमांसा आरभ्यते समारभ्यत इत्यर्थः।
मीमांसा तदर्थ निर्णयोपयोगी। अच्छा, मीमांसा और सप्तम्यंत पाठे भी अयमेव अर्थः यद्वा च सप्तम्यंत पाठे भी अर्थः पूर्ववत्येव भवति। यह कर्म ब्रह्म परभागद्वय समुदायात्मके वेदे य उपनिषद भागः तत्र मीमांसा तदर्थ तदर्थ निर्णयो निर्णयोपयोगी नियोपयोगी न्याय प्रथन पर ग्रथन सूत्र संदर्भात्मिका समारभ्यते न्याय ग्रथन इत्यर्थः। परसूत्र संदर्भात्मिका समारभ्यत इत्यर्थः। समारंभ इत्यस्य अर्थः एवं परिभाषितः। भाषितम्। न्याय सूत्र उपनिषदि मीमांसा तदर्थ निर्णयोपयोगी न्याय ग्रथन परसूत्र संदर्भात्मिका समारभ्यत इत्यर्थः। पूजित विचारवाची मीमांसक शब्दो अत्र तदुपयोगी न्याय ग्रथने तदर्थ सूत्र संदर्भ रूपे शास्त्रे वा लक्षणा वर्तते। मीमांसा नाम पूजित विचारः। तत्र पूजित विचारोपयोगी न्याय ग्रथने तदर्थ सूत्र संदर्भ रूपे शास्त्रे लक्षणया वर्तते मीमांसा। अतः कर्म मीमांसा ब्रह्म मीमांसा केचित् उपनिपूर्वाद शतृविशरण गत्यावसादनार्थेषु इति धातोः अवसादनार्थ विषयात् क्विपि पुरा एभ्यो उपनिषद इत्यस्य अर्थः किं कृतं? व्युत्पत्तिः उपनिपूर्वकम् उपनिषद उपसमीपे परब्रह्मणो निषीदन्ति वर्तन्त इत्युपनिषदो वेदान्ताः। ये अस्य केवलं नैरुक्तिकी व्युत्पत्तिः वर्तते। व्याकरण दृष्ट्या उपसमीपम् उपनिपूर्वकम् उपसर्गपूर्वकं नियुपसर्गपूर्वकं शदिलिरि विशरणगत्यवसादनार्थे धातोः अवसादनार्थ विषयात् क्विपन्तं क्विप् प्रत्यये कृते सति निष्पतत् साधनेषु वेदान्तेषु लक्षणया वर्तन्त इति वदन्ति। केचित् नाम अस्माकं शाङ्करभाष्ये एवं लिखितं। तदाहु ये शाङ्कर कठोपनिषदि एवं वर्तते। उपनिपूर्वकं क्विबन्धस्य सदैव अर्थस्य स्मरणात्। कठोपनिषद भाष्ये शाङ्कर भाष्ये उपनिपूर्वकं सदेः सदलिरि धातोः क्विबन्धस्य एवं अर्थस्य स्मरणात्। निषादयति निषीदो निषादयति निषातयति निषादयति निषातनं भवति उत्तेजनं निषातयति संसार दुःखान् निषातयति संसार रोगादि दुःखान् इत्युपनिषत्। उपनिपूर्वं क्विबन्तस्य सदेर् एवमर्थस्य स्मरणात् इति भगवान् भाष्यकार। अत्र केचित् इति पदेन शाङ्करभाष्यम् अभिप्रेतम्। शदिलिरिविशरणगत्या इति धातुः साक्षात् संसारमूलस्य नितराम् अवसादनीयेषु ब्रह्मविद्यासु एव प्रसिद्ध इति सोऽपि तत्साधनेषु वेदान्तेषु लक्षणया इति वर्तन्त इति वदन्ति। सोऽपि अर्थात् सोऽपि उपनिषत् शब्दः साक्षात् संसारमूलस्य नितराम् अवसादनेषु ब्रह्मविद्यासु एव प्रसिद्धम्। ये तु इमाम् औपनिषद ब्रह्मविद्यां स्वात्माभेदेन अभ्युपगच्छन्तः सन्तः तेषाम् अविद्या संसार रोगादि दोषान् नितरान् निशातयति उपनिपूर्वकं क्विबन्तस्य सदैरेवमर्थस्य स्मरणात् इति भाष्यकारः। तेषाम् अपि मतम् एभ्यः प्रोक्तं यत् लक्षणया तत् वर्तते इति वदन्ति। यदाहु प्रवृत्तिहेतु निशेषांस्तन्मूलोच्छेदकत्वतः यतो अवसादेत् विद्या तस्माद् उपनिषद् भवेत्। यथोक्त विद्या बोधित्वात् बन्धोऽपि भेदतः
भवेदुपनिषन्नाम लाङ्गलं जीवनं यथा इति तस्मिन् पक्षे मोक्षसाधनविद्यायाः च कस्योपनिषत् शब्दस्य साधनेषु वेदान्तेषु तद्विषये ब्रह्मणि अपि लक्षणोपपत्तेः श्रुतोपनिषत् गत्या विधानाच्च इति श्रुतोपनिषद् पदस्य भाष्ये ब्रह्मपरतया व्याख्यास्यमानत्वात् उपनिषदं बहु ब्रूहि य एतामेव ब्रह्मोपनिषदं वेद इत्यादि श्रुतिषु उपदेश्यं वेदे च अर्थ एव उपनिषत् शब्द प्रयोग दर्शनात् च औपनिषदी इत्यस्य ब्रह्मणि इति वार्थो ग्राह्यः। तो असौ तत्र असहमतः। श्रीकण्ठाचार्यः तत्र भवेद् उपनिषन्नाम लाङ्गलं जीवनं यथा इति किं भवति? लाङ्गलं हल इति पर्यायः। भवेद् उपनिषन्नाम लाङ्गलं जीवनं यथा, यथा जीवनं लाङ्गलं येन कर्षणादिकं क्रियते तत् कस्यचित् जीविका साधनत्वात् तस्यैव नाम जीवनं भवति। तत् किं लक्षणया यथोक्तविद्याबोधित्वात् ग्रन्थोऽपि तदभेदतः। उपनिषद यतो अवसादेति एवं अर्थस्य स्मरणात् क्वचित् मन्ये पुराणादिषु स्मृतिषु वा उपनिषत् पदस्य एवं विधो अर्थः प्रोक्तम्। किन्तु अत्र तस्मिन् पक्षे मोक्षसाधन विद्यावाचकस्य उपनिषत् शब्दस्य तत्साधनेषु वेदान्तेषु तद्विषये ब्रह्मणि लक्षणोपपत्ति। ब्रह्मणि उपनिषद् इति पदस्य लक्षणाया एव उपपत्तिर्भवति। श्रुतोपनिषत् कगत्या विना चेति ब्रह्मसूत्रेण अत्र उपनिषद् पदस्य भाष्ये परब्रह्मतया व्याख्यास्यमानत्वात् उपनिषदं ब्रोभिः एतामेव उपनिषदं वेद इत्यादि श्रुतिषु उपदेशे वेद्ये च अर्थ एव उपनिषत् शब्द प्रयोग दर्शनात् उपनिषदी इत्यस्य उपनिषद् इत्यस्य ब्रह्मणि इति वा अर्थो ग्राह्य। अर्थान्तरे इह उपनिषदी इत्यस्य ब्रह्मणि इह उपनिषदी मीमांसा आरभ्यते, अर्थात इह ब्रह्मिणी मीमांसा आरभ्यते। विचारशास्त्रस्य हि अव्यवधानेन वेदान्तवत् व्यवधानेन ब्रह्मापि विषय इति भाष्यकारः प्रथमसूत्रव्याख्यानसमये क्वचित् तदुपनिषत् शास्त्रं विचारणीयम् इत्यन्यत्र ब्रह्मापि निरतिशयश्रेयस्करं विचारणीयम् इति उभयथा अपि सूत्रतात्पर्यं वक्ष्यति। अग्रे ब्रह्मणः व्यवधानेन ब्रह्मापि विषय इति अस्य औपनिषदी इति अत्र ब्रह्मापि विषयः। यत् जिज्ञासा प्रथमे सूत्रे वर्तते अथा तु ब्रह्म जिज्ञासा इति, तत्र ब्रह्मा विषयः भवति। उपनिषद यतो हि उपनिषद एव औपनिषदी इत्यनेन ब्रह्मणि जिज्ञासा ब्रह्मणि वा अर्थो ग्राह्य वैकल्पिकेन। इह च कर्मवत् कर्मरूप वेदार्थ समुदाये ब्रह्मणि मीमांसा समारभ्यत इति वाक्यस्य अर्थः। अत्र अयम् आशयः। अग्रे वक्ष्यामः, श्वः वा पठामः? ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरगकक्षं चन्द्रचूडं त्रिनेत्रं विधितविविधभूषं दक्षिणामूर्तिमीडे। दधतमुरगकक्षः चन्द्रचूडं त्रिनेत्रं विधितविविधभूषं दक्षिणामूर्तिमीडे। नारायण। प्रणमामि श्रीचरणः।